शुक्लां विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। यस्य तुलद्वक्त्रात्या पारिषद्ध्या परशतं विघ्नं निघ्नं सततं विश्वक्सेनं तमाश्रये। ओं भूः ओं भुवः ओं सुवः ओं मः ओं जनः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। आत्मतत्त्वं शोधयामि स्वाहा, विद्यातत्त्वं शोधयामि स्वाहा, शिवतत्त्वं शोधयामि स्वाहा, सर्वतत्त्वं शोधयामि स्वाहा। गणानां त्वा गणपतिं हवामहे कविं कवीनामवस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोदभिश्रीदसादनम्। ओं महागणाधिपतये नमः। ओं भूः ओं भुवः ओं सुवः ओं मः ओं जनः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओमापकज्योतिरसमृतं ब्रह्मा भूर्भुवस्वरो। ममोभास समस्त द्वेक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं श्री हनुमत् मंत्र जप प्रसाद सिद्धि साधय साधय। ममोभास समस्त द्वेक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं श्री हनुमत् मंत्र जप प्रसादं सिद्धि साधय साधय। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अस्य श्री हनुमन् मंत्रस्य श्रीरामचंद्रो भगवान् ऋषि अनुष्टुप् छन्दः श्री हनुमान् देवता ह्रीं बीजं ह्रीं श्रीं शक्तिः किल किल बूबूकारिणे इति कीलकं। ह्रीं बीजं श्रीं शक्तिः किल किल बूबूकारिणे इति कीलकं। सर्वारिष्टनिवारणार्थे जपे विनियोगः। सर्वारिष्टनिवारणार्थे जपे विनियोगः। सर्वारिष्टनिवारणार्थे सिद्धिः साधय साधय। ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, ह्रां अनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ह्रूं करतलकरपृष्ठाभ्यां नमः इति करन्यासश्च अङ्कन्यासः। ऐं हृदयाय नमः, ह्रीं शिरसे स्वाहा, श्रीं शिखायै वषट्, ह्रां कवचाय हुं, ह्रीं नेत्रत्राय वौषट्, ह्रूं हस्त्राय वट्, भूर्भुवस्वरों इति दिग्बन्तः ध्यानम्। वन्दे विद्युज्ज्वलनविलसद्ब्रह्मसूत्रोज्ज्वलन्तं कर्णद्वन्तवे कनकरसिते कुण्डले धारयन्तं सत्कौबीनं कविवावृतं कामरूपं कबीन्त्रं पुत्रं वायो रीनासूदासुगदं वज्रदेहं वरेण्यं। वन्दे विद्युज्ज्वलनविलसद्ब्रह्मसूत्रोज्ज्वलन्तं कर्णद्वन्तवे कनकरसिते कुण्डले धारयन्तं सत्कौबीनं कविवावृतं कामरूपं कबीन्त्रं पुत्रं वायो रीनासूदासुगतं वज्रदेहं वरेण्यं। वन्दे विद्युज्ज्वलनविलसद्ब्रह्मसूत्रोज्ज्वलन्तं कर्णत्वन्तवे कनकरसिते कुण्डले धारयन्तं सत्कौबीनं कविवावृतं कामरूपं कपीन्त्रं पुत्रं वायो रीनासुधासुगतं वज्रदेहं वरेण्यं। लं पृथिव्यात्मने गन्धं समर्पयामि, हं आकाशात्मने पुष्पैः पूजयामि, यं वायुवात्मने दुबमाघ्रापयामि, रं अग्न्यात्मने दीपं दर्शयामि, वम अमृतात्मने अमृतमहानैवेद्यं निवेदयामि, संसर्वात्मने सर्वोपचारपूजां समर्पयामि। मन्त्र ॐ ऐं ह्रीं श्रीं हनुमते रामदूताय लङ्का विध्वंसनाय अञ्जनागर्भसम्भूताय शाकिनी ठाकिनी विध्वंसनाय किल किल बूबूकारिणे विभीषणाय हनुमद्देवाय ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ह्रूं फट् स्वाहा भूर्भुवस्वरों इति दिग्विमोहः। ॐ ऐं ह्रीं श्रीं हनुमते रामदूताय लङ्का विध्वंसनाय अञ्जनागर्भसम्भूताय शाकिनी ठाकिनी विध्वंसनाय कील कील पूपूकारिणे विभीषणाय हनुमन्देवाय ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ह्रूं फट् स्वाहा। ओम भूः ओम भुवः ओम स्वः ओम मः ओम जनः ओम तपः ओम सत्यम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम आपकज्योतिरसक अमृतं ब्रह्मा भूर्भुवः सुवरों। ऐं हृदयाय नमः। ह्रीं शिरसे स्वाहा। श्रीं शिखायै वषट्। ह्रां कवचाय हुं। ह्रीं नेत्रत्राय वौषट्। ह्रूं अस्त्राय पट्। भूर्भुवः सुवरों इति दिग्विमोहः ध्यानं। वन्दे विद्युज्ज्वलनविलसद्ब्रह्मसूत्रोज्ज्वलन्तं कर्णत्वन्तवे कनकरसिते कुण्डले धारयन्तं सत्कौबीनं कविवावृतं कामरूपं कपीन्द्रं पुत्रं वायोरिन वायोरभि न सुदसो कथं वज्रदेहं वरेण्यं। वन्दे विद्युज्ज्वलनविलसद्ब्रह्मसूत्रोज्ज्वलन्तं कर्णत्वन्तवे कनकरुसिते कुण्डले धारयन्तं सत्कौबीनं कविवावृतं कामरूपं कवीन्द्रं पुत्रं वायोरिन सुदसु कथं वज्रदेहं वरेण्यं। लां पृथिव्यात्मने गन्धं समर्पयामि। हं आकाशात्मने पुष्पै पूजयामि। यं वायुवात्मने धूपमाघ्रापयामि। रं अग्न्यात्मने दीपं दर्शयामि। वं अमृतात्मने अमृतं महानैवेद्यं निवेदयामि। सं सर्वात्मने सर्वोपचारपूजां समर्पयामि। गुह्यादिगुह्य गोप्ता त्वं गृहाणास्मत्कृतं शवं सिद्धिर्भवतु मे देव त्वत्प्रसादान्मयस्थिरा। गुह्यादिगुह्य गोप्ता त्वं गृहाणास्मत्कृतं शवं सिद्धिर्भवतु मे देव त्वत्प्रसादान्मयस्थिरा। अपसर्पन्तु ते भूता ये भूता भुवि संस्थिता। ये भूता विघ्नकर्तारस्ते गच्छन्तु शिवाज्ञया। अपसर्पन्तु ते भूता ये भूता भुवि संस्थिता। ये भूता मम विघ्नकर्तारस्ते गच्छन्तु शिवाज्ञया। अपसर्पन्तु ते भूता ये भूता भुवि संस्थिता। ये भूता मम विघ्नकर्तारस्ते गच्छन्तु शिवाज्ञया। ॐ ॐ ऐं ह्रीं श्रीं भद्रकाल्यै नमः। ॐ ऐं ह्रीं श्रीं भैरवाय नमः। ॐ ऐं ह्रीं श्रीं लम्बोदराय नमः। ॐ आत्मतत्त्वं शोधयामि स्वाहा। विद्यातत्त्वं शोधयामि स्वाहा। शिवतत्त्वं शोधयामि स्वाहा। सर्वतत्त्वं शोधयामि स्वाहा। शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। प्राणायामम्। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुवरों। ममोभार्त समस्त दुरेक्षयध्वार श्री परमेश्वर प्रीत्यर्थं श्रीमन्नारायण प्रीत्यर्थं सर्वलोक सर्वदेवता प्रीत्यर्थं सर्वलोक सर्वभूत प्रीत्यर्थं सर्वलोक सर्वगणपत्नीं प्रीत्यर्थं सर्वलोक सर्व देवतापत्नीं प्रीत्यर्थं सर्वलोक सर्व ऋषि ऋषिपत्नीं प्रीत्यर्थं करिष्यमाणस्य कर्मणः मम निर्विघ्नेन। परिसमाप्त्यर्थम् आथौ विघ्नेश्वरपूजां करिष्ये। आ ब्रह्मलोकादासेक्षाता लोकालोकपर्वतात् ये वसन्ति द्विजा देवास्तेभ्यो नित्यं नमो नमः। पृथिव्या मेरुभृष्टा ऋषिः सुतलं चन्तः कूर्मो देवता पृथिवी द्वया त्रिता लोका देवी त्वं विष्णुना त्रिता द्वञ्च धारय मां देवी पवित्रं चासनं गुरु। घंटा पूजा। गुरुस्तोत्रम्। हा ब्रह्मलोकादासेक्षाता लोकालोकपर्वतात् ये वसन्ति द्विजा देवास्तेभ्यो नित्यं नमो नमः। ऐंकार रींकार रगस्य युक्त श्रींकार कूटार्थ महाविभूध्या ओंकार मर्म प्रतिपादिनीभ्यां नमो नमः। ॐ क्लीं श्री गुरुपादुकाभ्यां नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अस्य श्री आसन महामन्त्रस्य पृथिव्या मेरुभृष्टा ऋषिः सुतलञ्च सन्तः कूर्मो देवता आसने विनियोगः पृथ्वी द्वया त्रिता लोका देवी त्वं विष्णुना त्रिता त्वञ्च तारय मां देवी पवित्रं चासनं गुरो। योगासनाय नमः, वीरासनाय नमः, चरासनाय नमः। ॐ ऐं ह्रीं श्रीं ॐ ह्रीं आधारशक्ति कमलासनाय नमः। ॐ ऐं ह्रीं श्रीं रक्त द्वादश शक्तियुक्ताय द्वीपनाथाय नमः। ॐ ऐं ह्रीं श्रीं रक्त द्वादश शक्तियुक्ताय द्वीपनाथाय नमः। ॐ घण्टपूजा। ॐ जयत्वनी मन्त्रमातः स्वाहा। आगमार्थं तु देवानां गमनार्थं तु रक्षसां घण्टारवं करों याथो देवदाह्वानकारणम्। विघ्नेश्वरपूजा। अस्मिन् हरित्राबिम्बे श्री विघ्नेश्वरं ध्यायामि, आवाहयामि, आसनं समर्पयामि, पादयोभात्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, स्नपयामि, स्नानानन्तरम् आचमनीयं समर्पयामि, वस्त्रं समर्पयामि, उपवीतं समर्पयामि, दिव्यपरिमलगन्धान् धारयामि, अक्षतान् समर्पयामि, पुष्पै पूजयामि। सुमुखाय नमः। ॐ क्लीं सुमुखाय नमः। ॐ क्लीं एकदन्ताय नमः। ॐ क्लीं कपिलाय नमः। ॐ क्लीं गजकर्णाय नमः। ॐ क्लीं लम्बोदराय नमः। ॐ क्लीं विकटाय नमः। ॐ क्लीं विघ्नराजाय नमः। ॐ क्लीं विनायकाय नमः। ॐ क्लीं धूमकेतवे नमः। ॐ क्लीं गणाध्यक्षाय नमः। ॐ क्लीं बालचन्द्राय नमः। ॐ क्लीं गजाननाय नमः। ॐ क्लीं वक्रतुण्डाय नमः। ॐ क्लीं शूर्पकर्णाय नमः। ॐ क्लीं हेरम्भाय नमः। ॐ क्लीं स्कन्दपूर्वजाय नमः। ॐ क्लीं सिद्धिविनायकाय नमः। ॐ क्लीं महागणपतये नमः। ॐ क्लीं श्री पंचमुख आञ्जनेय मम आत्मानं रक्ष रक्ष। ॐ क्लीं श्री महात्रिपुरसुन्दरी आत्मानं मम रक्ष रक्ष। ॐ श्री गुरो दक्षिणामूर्ते भक्तानुग्रहकारक अनुज्ञां देहि भगवान्। श्रीचक्रयजनाय मे अतिक्रूर महाकाय कल्पान्त दहनोपम भैरवाय नमस्तुभ्यम् अनुज्ञां दातुमर्हसि। ॐ असो नीते पुनरस्मासु चक्षुषो पुनः प्राणमिघनो देहि भोगम् ज्योक्पश्यें सूर्यमुश्रन्तमनुमते मृळया नस्वस्ति। ॐ असो नीते पुनरस्मासु चक्षुः पुनः प्राणमिह नो देहि भोगम् ज्योक्पश्येमसूर्यमुश्रन्तमनुमते मृळया नस्वस्ति। ॐ असो नीते पुनरस्मासु चक्षुः पुनः प्राणमिह नो देहि भोगम् ज्योक्पश्येमसूर्यमुश्रन्तमनुमते मृळया नस्वस्ति। दीपदेवी महादेवी शुभं भवतु मे सता। यावद्भूजा समाप्तिः स्यात् तावत् प्रज्वल सुस्थिरा। दीपदेवी महादेवी शुभं भवतु मे सता। यावद्भूजा समाप्ति स्यात् तावत् प्रज्वल सुस्थिरा। दीपदेवी महादेवी शुभं भवतु मे सता। यावद्भूजा समाप्ति स्यात् तावत् प्रज्वल सुस्थिराः। ॐ धूपमाघ्रापयामि। दीपं दर्शयामि। नैवेद्यं निवेदयामि। कर्पूरनीराञ्जनं दर्शयामि। समस्तोपचारपूजान् समर्पयामि। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वथा इति प्रार्थ्य। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव मम सर्वकार्येषु सर्वथा इति प्रार्थ्य। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव मम सर्वकार्येषु सर्वथा इति प्रार्थय। ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव मम सर्वकार्येषु सर्वथा इति प्रार्थय। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुवरो। शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणे पार्श्वे सखाप्ते अस्मिन् वर्तमाने व्यवहारिके प्रभवाति षष्टि संवत्सराणां मध्ये जयनाम संवत्सरे अमुकनाम संवत्सरे सर्व अयने सर्व ऋतौ सर्वमासे सर्वभक्षे सर्वतिथीन् सुभतिथौ अमुकवासरयुक्तायां सर्ववासरयुक्तायां। सर्वनक्षत्रयुक्तायां शुभयोग शुभकरण सकल विशेषण विशिष्टायाम् अस्यां शुभतिथौ ममोभात समस्त दुर्दक्षयद्वारा श्रीमन्नारायण प्रीत्यर्थं श्री परमेश्वर प्रीत्यर्थं सर्वलोक सर्वदेवता प्रीत्यर्थं सर्वलोक सर्वदेवता पत्नी प्रीत्यर्थं सर्वलोक सर्व ऋषि पत्नी प्रीत्यर्थं सर्वलोक सर्व ऋषि प्रीत्यर्थं सर्वलोक सर्व मुनि प्रीत्यर्थं सर्वलोक सर्व मुनि पत्नी प्रीत्यर्थं सर्वलोक सर्वं प्रीत्यर्थं अस्माकं अश्विनी नक्षत्रे मेषरासौ जातस्य सुन्दरराजन् नाम्यां सुन्दरराजन् शर्मणः अस्माकं मम सककुटुम्बानां क्षेम धैर्य वीर्य विजय आयुर् आरोग्य ऐश्वर्याम् अभिवृद्ध्यर्थं समस्त दुरिदोपशान्त्यर्थं सर्वरोग निवारणार्थं सर्व मृत्यु जयावाप्त्यर्थं सर्व सर्व नष्टकार्य नाशनार्थं सर्व शून्य कार्य नाशनार्थं ओम अस्य श्री पंचमुखी हनुमते प्रसाद सिद्ध्यर्थं मम यावशक्ति ध्यान आवाहनादि षोडशोपचार पूजां करिष्ये। पंचमुखी हनुमत्सहस्र महामन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् पंचमुखी हनुमहान् देवता मारुदा आत्मजेति बीजम् अंजनी सुनुरिति शक्तिः लक्ष्मण प्राणता तेति कीलकम् श्रीरामचन्द्र हनुमत्प्रसाद सिद्ध्यर्थे पंचमुखी हनुमत्कवचस्तोत्रं जपे विनियोगः। श्री पंचमुखी आंजनेय भूजां कर्तुम् अनुग्रहाणां मम अनुगृह्णन्तो तदास्तो शोभनहार्ते क्षेमाय पुनरागमनाय च। देहो देवालय प्रोक्तो जीवो देवः सनातनः त्यजेत्तज्ज्ञान निर्माल्यं सोऽहं भावने पूजयेत्। देहो देवालय प्रोक्तो जीवो देवः सनातनः त्यजेत्तज्ज्ञान निर्माल्यं सोऽहं भावेन पूजयेत्। देहो देवालय प्रोक्तो जीवो देवः सनातनः त्यजेदज्ञान निर्माल्यं सोऽहं भावेन पूजयेत्। ॐ आं अंगुष्ठाभ्यां नमः, ह्रीं दर्जनीभ्यां नमः, क्रों मध्यमाभ्यां नमः, आं अनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, क्रों करतलकरपृष्ठाभ्यां नमः, हां हृदयाय नमः, ह्रीं शिरसे स्वाहा। क्रों शिखायै वषट्। आं कवचाय हुं। ह्रीं नेत्रत्राय वौषट्। क्रों अस्त्राय फट्। भूर्भुवस्वरों इति दिग्बन्तः। ध्यानम्। रक्ताम्बोधिस्तबोधल्लसत्तरुणसरोजा आदिरूढागराब्जै पाशं कोदण्डमिक्षोद्भव मणिगुणमभ्यङ्कुशाशं पञ्चबाणान् बिभ्राणासृक्कपालं क्रिये त्रिनयनललिता त्रिनयनलसिता भीनवक्षोरुहाढ्या देवी बालार्घवर्णा भवतु सुखकरी प्राणशक्ति परानः। लं पृथिव्यात्मिकै गन्धं समर्पयामि। हं आकाशात्मिकै पुष्पाणि समर्पयामि। यं वायुवात्मिकायै धूपमाघ्रापयामि। रं अग्नियात्मिकायै दीपं दर्शयामि। वम अमृतात्मिकायै अमृतं महानैवेद्यं निवेदयामि। सं सर्वात्मिकायै सर्वोपचारपूजां समर्पयामि। हां ह्रीं क्रों क्रों ह्रीं आं यरलवचशस हों अंस सोऽहं सोऽहं अंसः। अस्यां मूर्तौ जीवत्तिष्ठतो। अस्यां मूर्तौ सर्वेन्द्रियाणि मनस्त्वक्चक्षुश्रोत्रजिह्वा क्राणवाक्पाणिपादपायुवस्ताघ्यानि प्राणापान व्यानोधानसमानश्चा आगद्य सुगञ्चिरं तिष्ठन्तु स्वाहा। असो नीते पुनरस्मासु चक्षुः पुनः प्राणमिह नो देहि भोगं योक् पश्येम सूर्यमुश्रन्तमनुमते मृळया न स्वस्ति। 15 संस्कारार्थं 15 वारं प्रणवजपं कृत्वा आवाहितो भव, स्थापितो भव, सन्निहितो भव, सन्निरुद्धो भव, अवकुण्ठितो भव, सुप्रीतो भव, सुप्रसन्नो भव, सुमुखो भव, वरदो भव, प्रसीद प्रसीद स्वामिन्ने सर्वजगन्नाथ देवी सर्वजगन्नायिके यावद्भूजा अवसानकं धावत्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं गुरो इति प्राणप्रतिष्ठा। अत आं अङ्गुष्ठाभ्यां नमः, ह्रीं दर्जनीभ्यां नमः, क्रों मध्यमाभ्यां नमः, आं अनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, क्रों करतलकरपृष्ठाभ्यां नमः, हां हृदयाय नमः, ह्रीं शिरसे स्वाहा, क्रों शिखायै वषट्, आं कवचाय हुं, ह्रीं नेत्रत्राय वौषट्, क्रों अस्त्राय फट्, भूर्भुवस्वरों इति दिग्विमोगग। ध्यानम्। रक्ताम्बोधिस्तबोधोल्लसत्तरुणसरोजातिरूढाकराब्जै पाशं कोदण्डमिक्षुद्भवमलि गुणमभ्यङ्कुशं पञ्चबाणान् बिभ्राणासृक्कपालं त्रिनयनलसिता भीनवक्षोरुहाढ्या देवी बालार्घवर्णा भवतु सुखकरी प्राणशक्ति परानः। लं पृथिव्यात्मिकायै गन्धं समर्पयामि। हं आकाशात्मिकायै पुष्पै पूजयामि। यं वायुवात्मिकायै धूपमाघ्रापयामि। रं अग्नियात्मिकायै दीपं दर्शयामि। वं अमृतात्मिकायै अमृतं महानैवेद्यं निवेदयामि। सं सर्वात्मिकायै सर्वोपचारपूजां समर्पयामि। हां ह्रीं क्रों क्रों ह्रीं हां यारलवचस शस हों अंस सोऽहं सोऽहं अंसः। हंसहंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। अस्यां मूर्तौ जीवत्तिष्ठतो। अस्यां मूर्तौ सर्वेन्द्रियाणि मनस्त्वक्चक्षुश्रोत्रजिह्वा क्राणवाक्वाणिपादपायुवस्ताघ्यानि प्राणापानव्यानोधानसमान आशागद्यः सुगञ्चिरं तिष्ठन्तु स्वाहा। असो नीते पुनरस्मासु चक्षुः पुनः प्राणमिह नो देहि भोगं ज्योक् पश्येम सूर्यमुश्चरन्तमनुते मृळा आया न स्वस्ति। आवाहितो भव, स्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव सुप्रीतो भव सुप्रसन्नो भव सुमुखो भव वरदो भव प्रसीद प्रसीद स्वामिन्ने सर्वजगन्नाथ देवी सर्वजगन्नायिके यावद्भूजावसानकम् धावत् त्वं श्री पंचमुख आञ्जनेय प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं गुरो। ॐ सर्वकल्याणदातारं सर्वभावग्नवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्ववापद्गणवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्ववाभक्तनवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। श्रीराघवं दशरात्मजाभ्रमेयं सीतापतिं रघुलान्वय रत्नदीपम् अजानुबाहुमरविन्ददलायदाक्षं ராமம் நிசாச்சரவிநாசகரம் நமாமி. அஞ்சிலே ஒன்று பெற்றான் அஞ்சிலே ஒன்றைத் தாவி அஞ்சிலே ஒன்றாராக ஆரியற்காக ஏவி ஆரியற்காக ஏகி அஞ்சிலே ஒன்று பெற்ற அணங்கு கண்டு அயலாரூரில் அஞ்சிலே ஒன்றை வைத்தான் அவன் நம்மை அழித்து காப்பான். ஓம் यक्षाय कुबेराय वैश्रावणाय धनधान्याधिपतये धनधान्य समृद्धिमे देगिदाभय स्वाहा। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोहतामजाट्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। उत्कीद प्रणवोत्कीद सर्ववाकीश्वरेश्वर सर्ववेदमयाच्चिन्त्यः सर्वं बोधय बोधय। उत्कीद प्रणवोत्कीद सर्ववाकीश्वरेश्वर सर्ववेदमयाच्चिन्त्यः सर्वं मम बोधय बोधय। उत्कीद प्रणवोत्कीद सर्ववाकीश्वरेश्वर सर्ववेदमयाच्चिन्त्य मम सर्वं ईक्षणमे बोधय बोधय। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशाय हनुमन्तम् उपास्महे। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशाय हनुमन्तम् उपास्महे। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशाय हनुमन्तम् उपास्महे। श्रीरामदूतमहादीरुद्र वीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्रं नमोऽस्तु ते। श्रीरामदूतमहाधीर रुद्र वीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते। श्रीरामदूतमहाधीर रुद्रवीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते। श्रीरामदूतमहाधीर रुद्रवीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते। असाध्यः साधकस्वामिन् असाध्यं तव किं वतः रामदूतकृपासिन्धो मत्कार्यं दासय प्रभो। असाध्यः साधकस्वामिन् असाध्यं तव किं वत रामदूतकृपासिन्धो मत्कार्यं दासय प्रभो। असाध्यः साधकस्वामिन् असाध्यं तव किं वत रामदूतं कृपासिन्धो मत्कार्यं मम साधय प्रभो। अञ्जनानन्दनं वीरं जानकी शोकनाशनं कबीसमक्षहन्तारं वन्दे लङ्काभयङ्करं मनोजवं मारुततुल्यवेगं जितेन्द्रियं भुक्तिमदां वरिष्ठं वादात्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ नमो हनुमते पूर्वमुखे कविवराय सर्वदुरितापहराय स्वाहा। ॐ नमो हनुमते दक्षिणमुखे कराळनरसिंहाय समस्त चत्रुनाशाय अभीष्टसिद्धिदायकाय स्वाहा। ॐ नमो हनुमते दक्षिणमुखे कराळनारसिंहाय समस्त मम चत्रुनाशाय अभीष्टसिद्धिदायकाय स्वाहा। ॐ नमो हनुमते पश्चिममुखे वीरगरुडाय सर्वविषहराय सकल भूत प्रेत पिशाचादि शून्य सकल कारक नाशकाय सौभाग्य मम सिद्धिं गुरु कुरु स्वाहा। ॐ नमो हनुमते पश्चिममुखे वीरगरुडाय सर्वविषहराय सकल भूत प्रेत पिशाचादि सकल शून्यनाशकाय सकलग्रह पीठानाशकाय सर्वसौभाग्यं मम सिद्धिं कुरु कुरु स्वाहा। ओं नमो हनुमते उत्तरमुखे लक्ष्मीवराहाय दुष्टदानव संहारकाय मम अष्ट ऐश्वर्य सिद्धिं दापय स्वाहा। ओं नमो हनुमते उत्तरमुखे लक्ष्मीवराहाय दुष्टदानव संहारकाय ईक्षणमे दुष्टदानव संहारकाय मम ईक्षणमे अष्ट ऐश्वर्य सिद्धिं दापय सिद्धिः साधय साधय स्वाहा। ओं नमो हनुमते ऊर्ध्वमुखे हयग्रीवाय मोक्ष ज्ञान सिद्धिदाय सर्वविद्यासम्पत्प्रदाय सन्तानसिद्धिदाय स्वाहा। ओं नमो हनुमते ऊर्ध्वमुखे हयग्रीवाय मोक्ष ज्ञान सिद्धिदाय सर्वविद्यासम्पत्प्रदाय सन्तानसिद्धिदाय स्वाहा। ओम हरिमर्कडमर्कडाय स्वाहा। ओम हरिमर्कडमर्कडाय स्वाहा। ओम हरिमर्कडमर्कडाय स्वाहा। ओम क्लीं हरिमर्कडमर्कडाय स्वाहा। ओम क्लीं यक्षाय कुबेराय वैश्रावणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ओम क्लीं यक्षाय कुबेराय वैश्रावणाय धनधान्याधिपतये मम धनधान्य समृद्धि मे देहि दापय स्वाहा। जपाकुसुमसङ्कासं कास्यवेयं महात्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दतिसारङ्गदुषारापं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं धरणीगर्भसम्भूतं विद्युत्शान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं भक्तिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्तमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्पूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं संहितागर्भसम्भूतं तं राहं प्रणमाम्यहम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहं प्रणमाम्यहम्। पलासपुष्पसङ्कासं तारकाग्रगमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। சிறப்புருமணியே செவ்வாய் தேவே குறைவிலாது எனக்கு அருள்வாய் குணமுடன் வாழ மங்களச் செல்வாய் மலரடி போற்றி அங்காரகனே என் அவதிகள் நீக்கு. சிறப்புருமணியே செவ்வாய் தேவே குறைவிலாது அருள்வாய் குணமுடன் வாழ எனக்கு மங்களச் செவ்வாய் மலரடி போற்றி அங்காரகனே என் அவதிகள் நீக்கு. குணமிகு வியாழக் குரு பகவானே மணமுன வாழ்வு மகிழ்வுடன் அருள்வாய் பிரகஸ்பதி வியாழப் பரகுரு நேசா கிரகதோஷம் இன்றி கடாட்சித்து அருள்வாய் எனக்கு. சுக்ரமூர்த்தி சுபமிக ஈவாய் வக்ரமின்றி வரமிகுந்தருவாய் வெள்ளிச் சுக்ர விந்தகவேந்தே எனக்கு அள்ளி கொடுப்பாய் அடியார்க்கு அருளே. சங்கடம் தீர்க்கும் சனி பகவானே மங்களம் பொங்க மனம் வைத்தருள்வாய். சங்கடம் தீர்க்கும் சனி பகவானே எனக்கு மங்களம் பொங்க மனம் வைத்தருள்வாய். சச்சரவின்றி சாகா நெறியில் இஜ்ஜகம் வாழ எனக்கு இன்னருள் தாதா. அரவெனும் ராகு ஐயனே போற்றி கரவாதருள்வாய் கஷ்டங்கள் நீக்கி ஆகவருள் புரியனைத்திலும் வெற்றி ராகுக்கனியே ரம்மியா போற்றி. ஆகவருள் புரி எனக்கு அனைத்திலும் வெற்றி ராகுக்கனியே ரம்மியா போற்றி. கேதுத்தேவே கீர்த்தி திருவே பாதம் போற்றி பாபம் தீர்ப்பாய். கேதுத்தேவே கீர்த்தி திருவே பாதம் போற்றி என் பாபம் தீர்ப்பாய். வாதம் வம்பு வழக்குகள் இன்றி கேதுத்தேவே என் கேண்மையாய் ரக்ஷி, என்னை கேண்மையாய் ரக்ஷி. எங்கள் குறைகள் எல்லாம் தீர்க்கும் திங்களே போற்றி, திருவருள் தருவாய் போற்றி. சந்திரா போற்றி, சத்குரு போற்றி, என் சங்கடம் தீர்ப்பாய் சதுரா போற்றி. சிவமாய் வாழ சீரருள் புரியும் ஞாலம் புகழும் ஞாயிறே போற்றி. சூர்யா போற்றி, சுந்தரா போற்றி, வீர்யா போற்றி, என் வினைகள் களைவாய். விரிஞ்சி பஞ்சத்வம் விரஜதி ஹரிரா ஆப்னோதி விரதம் விநாசம் கீனாகோ பஜதி ததனோ யாதி நிதனம் விதந்த்ரா மாகேந்திரீ வித்திரபி சம்மீலதி திருசாம் மகாசம்ஹாரேஸ்மின் விஹரதி சதி त्वन्पतिरसौ विरिञ्चि पञ्चत्वं विरजति हरिराप्नोति विरथं विनाशं कीनाहो भजति धनतो याति निधनं वितन्त्रा माहेन्द्री वित्तिरपि सम्मीलति दृशां महासंहारेऽस्मिन् विहरति सति ध्वन्पतिरसौ विरिञ्चि पञ्चत्वं विरजति हरिराप्नोति विरथं विनाशं कीनासो भजति धनतो याति निधनं वितन्त्रा माहेन्द्री विद्धिरपि सम्मीलति दृशां महासंहारेऽस्मिन् विहरति सति त्वन्पतिरसौ विरिञ्चि पञ्चत्वं विरजति हरिराप्नोति विरथं विनाशं कीनाहो भजति धनतो याति निधनं वितन्त्रा माहेन्द्री विद्धिरपि सम्मीलति दृशां महासंहारेऽस्मिन् विहरति सति त्वन्पतिरसौ विरिञ्चि पञ्चत्वं विरजति हरिराप्नोति विरदं विनाशं कीनाहो भजति धनतो याति निधनं वितन्त्रा माहेन्द्री वित्तिरपि सम्मीलति दृशां महासंहारेऽस्मिन् विहरति सति त्वन्पतिरसन। त्वतन्यः पाणिभ्यामभयवरदो दैवदगणग त्वमेका नैवासी प्रकटितवराविध्यविनया भयात्रादुं तादुं बलमिपि च वाञ्छाशमधिगं शरण्ये लोकानां तव हि शरणावेव निपुणौ। त्वतन्यः पाणिभ्यामभयवरदो दैवदगणः त्वमेका नैवासी प्रकटितवरावीत्यभिनया भयात्रादुं तादुं बलमपि च वाञ्छासमधिगं शरण्ये लोकानां तव हि चरणावेव निपुणौ। त्वदन्यः पाणिभ्यामवयवरदो दैवदगणः त्वमेका नैवासि प्रकटितवरावीत्यभिनया भयात्रादुं तादुं बलमपि च वाञ्छासमधिगं शरण्ये लोकानां तव हि शरणावेव निपुणौ। त्वदन्यः पाणिभ्याम् अभयवरदो दैवदगणः त्वमेका नैवासि प्रकटितवरावीत्य अभिनया भयात्रादुं तादुं बलमपि च वाञ्छासमधिगं शरण्ये लोकानां तव हि शरणावेव निपुणौ। शरण्ये लोकानां तव हि शरणावेव निपुणौ। ॐ श्रीं ह्रीं ऐं कुबेरलक्ष्मी कमलधारिण्यै धनाकर्षिण्यै स्वाहा। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेथो मावह पद्मानने पद्मवोरो पद्माक्षी पद्मसम्भवे त्वन्मां भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। राजाधिराजाय प्रसज्ञसाहिनेः नमो वयं वै श्रवणाय कुर्महे। समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। जय मां लक्ष्मी, जय मां लक्ष्मी, जय मां लक्ष्मी। कनकरुचिरा काव्याज्ञाता शनैश्चरणोषिता श्रितगुरुबुधा पार्श्वत्रूपा द्विजाधिपसेविता विहित विभवा नित्यं विष्णोपदे मणिपादुके ध्वमसि महती विश्वेषां न सुभा आग्रहमण्डली। कनकरुचिरा काव्याज्ञाता शनैश्चरणोषिता श्रितगुरुबुधा पार्श्वत्रूपा द्विजाधिपसेविता विहित विभवा नित्यं विष्णोपदे मणिपादुके ध्वमसि महती विश्वेषां नः सुभग्रहमण्डली। कनकरुचिरा काव्याज्ञाता शनैश्चरणोषिता श्रितगुरुबुधा पार्श्वत्रूपा द्विजाधिपसेविता विहित विभवा नित्यं विष्णोपदे मणिपादुके ध्वमसि महती विश्वेषां नः शुभ आग्रहमण्डली। ॐ अञ्जनीसुनवे अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ पञ्चमुखी अनुमते करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनीसुनवे हृदयाय नमः। ॐ रुद्रमूर्तये ॐ अञ्जनीसुनवे हृदयाय नमः। ॐ रुद्रमूर्तये सरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुम्। ॐ रामदूताय नेत्रत्राय वौषट्। ॐ पञ्चमुखी अनुमते अस्त्राय फट् भूर्भुवस्वरम् इति दिग्बन्तः। ध्यानम् ध्यायेत् वानरनारसिंह कगराट् क्रोडास्ववक्त्रस्फुटं पद्माक्षं स्फुटपञ्चवक्त्ररुचिरं बालार्ककोटित्युदिम् हस्ते शूलकपाल मुत्करहलं गौमोदगीबूरुहं खट्वाङ्गाङ्कुशपाशपर्वतधरं पीताम्बरं वानरं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युधं कोटिसूर्य कराभासं कपिवन्त्रं सुतेजसं दंषट्रा आकराळवदनं भृगुडीकुटिलेक्षणं यस्य प्रदक्षिणं वक्त्रं नारसिंहं महात्पदम् पश्चिमं गारुडं वक्त्रं वज्रदुण्डं महाभुजं सर्वनाहप्रदमनं विषभूत निकृदन्ददं पश्चिमं गारुडं वक्त्रं वज्रदुण्डं महाबलं सर्वनाहप्रमदनं विषभूतनिकृदनम् उत्तरं सूकरं वक्त्रं कृष्णतीप्तनभोपमं पादाळनिधिभोन्तारं ज्वररोगादिकृदनम् ऊर्ध्वं हयाननं घोरं दानवन्तकरं परं पञ्चवक्त्रेण देवेशी तारकाख्यो महाहवे कुर्वन् सर्वनिदधानी पादाळ लवणाम्बसी कुर्वन् सर्वनिधनानी पादाळ लवणाम्बसी कुर्वन् सर्वनिधनानी पादाळ लवणाम्बसी कट्कत्रिशूलखट्वाङ्गं पासमाङ्कुशपर्वतं द्रुमं कौमोदगीकुण्डं तदानं हलमुत्कडं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं पीताम्बरधरं देवं दिव्याभरणभूषितं प्रोदासनोपविष्टं तं पञ्चवक्त्रं विभुं विनियोगग्रं विश्वमोहनं सर्वसाधनं सर्वरोगप्रशमनं सर्वपापहरं परं सर्वशत्रुक्षयकरं सर्वकामार्थदायकं पञ्चवक्त्रं हनुमन्तं सर्वलोकैकपूजितम् एवं ध्यात्वा जपेत् मन्त्रं प्रत्यहं नियतः पुमान्। उद्यन्मार्ताण्डकोटिप्रकटरुचयुतं चारुवीरासनस्थं मौञ्जीयज्ञोपवीता भरणमुरुषिका शोभिनं कुण्डलाभ्यां भक्तानामिष्टदां तं प्रणतमुनिजनैर्वेद नादप्रमोदं ध्यायेत् देवं विदयत्प्लवः कुलपतिं कोक्ष्पतीभूतवार्तिम्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीतानुक निवारणाय लङ्काविताहकाय महाबलप्रचण्डाय सप्त समुद्र निरालङ्किताय। पिङ्गळनयनाय अमितविक्रमाय सूर्यबिम्ब बालसेवकाय दुष्ट निरालम्बकृताय सर्वजीविती समानयन स्मर्ताय अङ्गद लक्ष्मण कविसैन्य प्राणनिर्वाहकाय दशकण्ठविध्वं सनाय रामेष्टाय फाल्गुनसखाय सीतासहित रामचन्द्र प्रसादकाय षट्प्रयोगाङ्गपञ्चमुखी हनुमते नमः। ॐ क्लीं ह्रीं मर्कडमर्कडाय वं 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 फट् स्वाहा। ॐ क्लीं ह्रीं हरिमर्कडमर्कडाय भं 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 फट् स्वाहा। ॐ क्लीं ह्रीं हरिमर्कडाय मर्कडाय ॐ क्लीं ह्रीं हरिमर्कडमर्कडाय भुं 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 त्रिषट् विनाशाय स्वाहा। ॐ क्लीं ह्रीं हरिमर्कडमर्कडाय खं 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 मारणाय स्वाहा। ॐ क्लीं ह्रीं हरिमर्कडमर्कडाय ठं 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 स्तंभनाय स्वाहा। स्तंभनाय स्वाहा। ॐ क्लीं ह्रीं हरिमर्कडमर्कडाय हूं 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 आक्रमसी सकलसम्पत्कराय स्वाहा। ॐ क्लीं ह्रीं हरिमर्कडमर्कडाय ऊर्ध्वमुखे हयग्रीवाय रुं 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 रुद्रमूर्तये सकल जननिर्वाहकारिणे पंचमुखी वीरहनुमते स्वाहा। उच्चाडनं कुरु गुरु राज्यं छं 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 सकलमूर्तये पंचमुखी वीरहनुमते परमन्त्र परतन्त्र उच्चाडनाय स्वाहा। ॐ खं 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 ॐ खं खं घं घं ङं चं छं झं झं ञं ठं ठं ढं डं णं तं थं धं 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 नं फं फं भं भं मं यं रं लं वं सं क्षं सं हं लं क्षं स्वाहा इति दिग्बन्तः। ॐ पूर्वमुखे पञ्चमुखी हनुमते महारुद्राय हौं ढं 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 सकलशत्रुसंहाराय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते कराळनृसिंहाय क्ष्णौं हां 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 सकलभूत छेददमनाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते कराळनृसिंहाय क्ष्णौं हां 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 सकलभूतप्रेत दमनाय स्वाहा। ॐ पश्चिममुखे वीरगरुडाय पञ्चमुखी हनुमते क्लौं मं ग्लौं मं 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 सकलविषहाराय स्वाहा। ॐ पश्चिममुखे वीरगरुडाय पञ्चमुखी हनुमते ग्लौं मं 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 सकलविषहाराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय हुं लं वं ॐ उत्तरमुखे आदिवराहाय हुं लं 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 सिंह नीलकण्ठमूर्तये पञ्चमुखी हनुमते अञ्जनीसुताय वायुपुत्राय सीतादुःखनिवारणाय लक्ष्मणप्राणरक्षकाय दशग्रीव। पीडाकराय श्रीरामचन्द्रपादुकादराय महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी वीरहनुमते नमः। ॐ उत्तरमुखे आदिवराहाय हुं लं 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 सिंहनीलकण्ठमूर्तये पञ्चमुखी हनुमते अञ्जनीसुदाय वायुपुत्राय सीतादुःखनिवारणाय लक्ष्मणप्राणरक्षकाय दशग्रीव पीडाकराय श्रीरामचन्द्रपादुकादराय महावीर्याय प्रथमब्रह्माण्डनायकाय पञ्चमुखी वीरहनुमते नमः। भूतप्रेतपिशाच ब्रह्मराक्षसग्रह परयन्त्र परतन्त्र उच्चाडनाय स्वाहा। सकलनिर्वाहकरण पञ्चमुखी हनुमते श्रौं झं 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 स्वाहा। महाकवच शापपडिञ्जनाय नमः। एकवारं पठे स्तोत्रं सर्वशत्रुविनाशनं, त्रिवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्तनं, त्रिवारं तु पठेन्नित्यं सर्वसम्पत्करं शुभं, चतुर्वारं पठेन्नित्यमायुर्वृद्धिकरं परं, पञ्चवारं पठेन्नित्यं वायोपुत्रवशीकरं, षष्ठवारं पठेन्नित्यं सर्वदेववशीकरं, सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम्, अष्टवारं पठेन्नित्यम् इष्टकामार्थसिद्धितं, नववारं पठेन्यस्तु राज्ययोगं समाप्नुयात्, दशवारं पठेन्यस्तु त्रैलोक्यज्ञानवान् भवेत्, दशवारं पठेद्यस्तु त्रैलोक्यज्ञानवान् भवेत्, एकादशं जपित्वा तु सर्वसिद्धिर्भवेत् तथा कवचं स्मरणादेव महाबलसमन्वितम्। इति श्रीसुदर्शनसंहितायाम् पञ्चमुखी श्रीहनुमत् श्रीमद्हनुमत्कवचं सम्पूर्णम्। ॐ भवनदनय सङ्कटहरण भवनदनय मम सङ्कटहरण मङ्गलमूर्तिरूप रामलगन सीता सहित हृदय पसहो सुरभोभ्य हनुमान चालीसा समाप्तः। ॐ क्लीं आञ्जनेयाय नमः। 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 ॐ रुद्रकर्म क्रूरकर्म रत्ननाभकृताकम अम्बोधिलङ्घन सिंह सत्यधर्म प्रबोधन। रुद्रकर्म क्रूरकर्म रत्ननाभकृतागम अम्बोधिलङ्घन सिंह सत्यधर्म प्रमोदन। रुद्रकर्म क्रूरकर्म रत्ननाभकृतागम अम्बोधिलङ्घन सिंह सत्यधर्म प्रमोदन। रुद्रकर्म क्रूरकर्म रत्ननाभकृतागम अम्बोधिलङ्घन सिंह सत्यधर्म प्रमोदन। नरनारायणस्तुभ्यो। नवनादमहेश्वर मेकलीकवशीकट्की प्राजिष्णुर्जिष्णुः शारथी। पुण्यश्लोक पुरारादिर्ज्योतिष्मान् सर्वरीपति किल ग्लीराव सन्त्रस्तभूतप्रेतपिशाचक। पुण्यश्लोक पुरारादिर्ज्योतिष्मान् सर्वरीपति किल ग्लीराव सन्त्रस्तभूतप्रेतपिशाचक। पुण्यश्लोक पुरारादिर्ज्योतिष्मान् सर्वरीपति किल ग्लीराव सन्त्रस्त भूतप्रेतपिशाचक। पुण्यश्लोक पुरारादिर्ज्योतिष्मान् सर्वरीपति किल ग्लीराव सन्त्रस्त भूतप्रेतपिशाचक। वरुणो वायुकदिमान् वायुः गौबेर ईश्वरः रविश्चन्द्रगुजः सौम्यो गुरुः काव्यः शनैश्चर राहुर्केतु मरुदोदादर्ता हर्ता समीरज। मसकी एकृत देवारी दैत्यारिर्मधुसूदन वरुणो वायुकदिमान् वायुः गौबेर ईश्वरः रविश्चन्द्र गुजः सौम्यो गुरुः काव्यः शनैश्चर राहुकेतु मरुन्दोथा आदर्था हर्ता समीरज। मसकीकृत देवारी दैत्यारिर्मधुसूदन वरुणो वायुकदिमान् वायुः गौबेर ईश्वरः रविश्चन्द्र गुजः सौम्यो गुरुः काव्यः शनैश्चर राहुकेतुर्मरुन्दोथा मरुद्दोथा दर्था हर्ता समीरज। मसकीकृत देवारी दैत्यारिर्मधुसूदन वरुणो वायुकदिमान् वायुः गौबेर ईश्वरः रविश्चन्द्र गुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुकेतुर्मरुद्दोथा तर्ता हर्ता समीरज। मसकीकृत देवारी दैत्यारिर्मधुसूदन। समीरधनयो क्षिरो वीरमारो जयप्रत जगन्मङ्गलः पुण्यपुण्यश्रवणकीर्तनः। समीरधनयो क्षिरो वीरमारो जयप्रतः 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 जगन्मङ्गलः पुण्यपुण्यश्रवणकीर्तनः। पुण्यकीर्ति पुण्यगति जगद्भावन भावन देवेशो ओमिद मेधावी रामभक्ति विनायक। जगत्राधा जगन्नाथो जगदीशो जनेश्वर। जय श्री सोहरीसश्च गरुडस्मय भञ्जन जगत्राता जगन्नाथो जगदीशो जनेश्वर जय श्री सोहरीसश्च गरुडस्मय भञ्जन जगत्राता जगन्नाथो जगदीशो जनेश्वर जय श्री सोहरीसश्च गरुडस्मय भञ्जन जगत्राता जगन्नाथो जगदीशो जनेश्वरः जय श्री सोहरीसश्च गरुडस्मय भञ्जनः जगत्राता जगन्नाथो जगदीशो जनेश्वरः जय श्री सोहरीसश्च गरुडस्मय भञ्जनः जगत्राता जगन्नाथो जगदीशो जनेश्वरः जय श्री सोहरीसश्च गरुडस्मय भञ्जनः जगत्राता जगन्नाथो जगदीशो जनेश्वरः जय श्री सोहरीसश्च गरुडस्मय भञ्जनः। वरुणो वायुगतिमान् वायुगौबेर ईश्वरः रविश्चन्द्रगुजः सौम्यो गुरुः काव्यः सनैश्वरः राहुकेतुर्मरुद्धोऽथा दर्था हर्था समीरजः मसकीकृतदेवारी दैत्यारिर्मधुसूदनः वरुणो वायुगतिमान् वायुगौबेर ईश्वरः रविश्चन्द्रगुजः सौम्यो गुरुः काव्यः सनैश्वरः राहुकेतुर्मरुद्धोऽथा दर्था हर्था समीरजः मसकीकृतदेवारी दैत्यारिर्मधुसूदनः वरुणो वायुगतिमान् वायुगौबेर ईश्वरः रविश्चन्द्रगुजः सौम्यो गुरुः काव्यः सनैश्वरः राहुकेतुर्मरुद्धोऽथा दर्ता हर्ता समीरजः मसकीकृतदेवारी दैत्यारिर्मधुसूदनः। पुण्यश्लोकपुरारादिर्ज्योतिष्मान् सर्वरीपति किलग्लीरावसन्त्रस्तभूतप्रेतपिशाचकग पुण्यश्लोकपुरारादिर्ज्योतिष्मान् सर्वरीपति किलग्रीरावसन्त्रस्तभूतप्रेतपिशाचकग पुण्यश्लोकपुरारादिर्ज्योतिष्मान् सर्वरीपति किलग्लीरावसन्त्रस्तभूतप्रेतपिशाचकग पुण्यश्लोकपुरारादिर्ज्योतिष्मान् सर्वरीपति किलग्लीरावसन्त्रस्तभूतप्रेतपिशाचकग पुण्यश्लोकपुरारादिर्ज्योतिष्मान् सर्वरीपति किलग्लीरावसन्त्रस्तभूतप्रेतपिशाचकग। असो नीते पुनरस्मासु चक्षुः पुनः प्राणमिह नो देहि बोहं जोक् पश्येम सूर्यमुच्छरन्तमनुमते मृळयानः स्वस्ति। 15 संस्कारार्थं 15 वारं प्रणवजपं कृत्वा आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव सुप्रीतो भव सुप्रसन्नो भव सुमुखो भव वरदो भव प्रसीद प्रसीद स्वामिन्ने सर्वजगन्नाथ देवी सर्वजगन्नायिके यावद्भूजावसानकं तावद्ध्वं प्रतिभावेन बिम्बेऽस्मिन् सन्निधिं गुरु इति प्राणप्रदुष्ठा। ॐ चन्दनाकरकस्तूरी चन्द्रकुक्कुलम संयुतं धूपं गृहाण वरद वरदे दूदपापे नमोऽस्तु ते। धूपमाग्रापयामि धूपानन्तरम् आचमनीयं समर्पयामि पुष्पै पूजयामि दीपं गृहाण देवे च देवेचि वर्तिद्रयः समन्वितम् अन्धकारे नमस्तुभ्यमज्ञानं विनिवर्धय दीपं दर्शयामि दीपानन्तरम् आचमनीयं समर्पयामि पुष्पै पूजयामि नैवेद्यम् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। देवसवितः सत्यं त्वत्तेन प्रशिञ्चामि अमृतोपस्तरणमसि प्राणाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा ब्रह्मणे स्वाहा। साल्यन्नं पायसादीनि। मोदकां च फलानि च नैवेद्यं सङ्गृहाणे च नैवेद्यं सङ्गृहाणे च नित्यतृप्त नित्यतृप्ते नमोऽस्तु ते। महानैवेद्यं निवेदयामि। मध्ये मध्ये अमृतपानीयं समर्पयामि। अमृताभिधानमसि। भूहीबलसमायुक्तं नाहवल्लीदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां कर्पूरताम्बूलं समर्पयामि। नीराञ्जनं न तत्र सूर्योपाति न चन्द्रतारकं नेमा विद्युतोपान्ति कुतोऽयमग्निः तमेव पान्तमनुपाति सर्वं तस्य पासा सर्वमितं विभरति। कर्पूरनीराञ्जनदीपं दर्शयामि। नीराजनानन्तरम् आचमनीयं समर्पयामि। पुष्पै पूजयामि। योऽपां पुष्पं वेत पुष्पवान् प्रजावान् वसुमान् भवति। चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् वसुमान् भवति। मन्त्रपुष्पं समर्पयामि। यानि गानि च पापानि जन्मान्तरकृतानि च दानि दानि विनश्यन्ति प्रदक्षिणः पदे पदे प्रदक्षिणे नमस्कारान् समर्पयामि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्यत् सकलं परस्मै नारायणायेति समर्पयामि। गुह्यादिगोप्त्रीत्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देव त्वत्प्रसादान्मयि स्थिरा। गुह्यादिगोप्त्रीत्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात्मयि स्थिरा। ओम श्रीरस्तु। ओम क्लीं पंचमुख आञ्जनेयाय नमः।